अथ श्री दत्तात्रेय सहस्रनाम स्तोत्रम् ब्रह्मांड पुराणोक्तम् निखिलागम तत्त्वज्ञ ब्रह्मज्ञानपरायण वदास्माकं मुक्त्युपायं सूत सर्वोपकारकम् सर्वदेवेषु को देवः सद्यो मोक्षप्रदो भवेत् को मनुर्वा भवेत् तस्य सद्यः प्रीतिकरो ध्रुवम्। सूत उवाच निगमागमतत्त्वज्ञो ह्यवधूतश्चिदम्बरः भक्तवात्सल्यप्रवणो दत्त एव हि केवलः सदा प्रसन्नवदनो भक्तचिन्तैकतत्परः तस्य नामान्यनन्तानि वर्तन्ते थाप्यदः परम्। दत्तस्य नाम साहस्रम् तस्य प्रीतिविवर्धनम् यस्त्विदं पठते नित्यं दत्तात्रेयैकमानसः मुच्यते सर्वपापेभ्यः स सद्यो नात्र संशयः अन्ते तद्धाम संयाति पुनरावृत्तिदुर्लभम्। अस्य श्रीमद्दत्तात्रेय सहस्रनाम स्तोत्रमन्त्रस्य अवधूत ऋषिः अनुष्टुप् छन्दः दिगंबरो देवता। ओं बीजं ह्रीं शक्तिः क्रौं कीलकम् श्री दत्तात्रेय प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम् दिगंबरं भस्म विलेपितांगम् बोधात्मकं मुक्तिकरं प्रसन्नम् निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तम्। अथ सहस्रनाम स्तोत्रम् दत्तात्रेयो महायोगी योगेशश्चामरप्रभुम् मुनिर्दिगंबरो बालो मायामुक्तो मदापहः। अवधूतो महानाथः शंकरो मरवल्लभः महादेवश्चादिदेवः पुराण प्रभुरीश्वरः। सत्वकृत् सत्वभृद्भावः सत्वात्मा सत्वसागरः सत्ववित् सत्वसाक्षी च सत्वसाध्योमराधिपः। भूतकृत् भूतभृच्चैव भूतात्मा भूतसंभवः भूतभावो भवो भूतवित्तथा भूतकारणः भूतसाक्षी प्रभूतिश्च भूतानां परमागतिः भूतसंगविहीनात्मा भूतात्मा भूतशंकरः भूतनाथो महानाथश्चादिनाथो महेश्वरः सर्वभूतनिवासात्मा भूतसंतापनाशनः सर्वात्मा सर्वभृत् सर्वः सर्वज्ञः सर्वनिर्णयः सर्वसाक्षी बृहद्भानुः सर्ववित् सर्वमंगलः शान्तः सत्यः समः पूर्णो ह्येकाकी कमलापतिः रामो रामप्रियश्चैव
विरामो रामकारणम् शुद्धात्मा पावनोऽनन्तः प्रतीतः परमार्थभृत् हंससाक्षी विभुश्चैव प्रभुः प्रलय इत्यपि सिद्धात्मा परमात्मा च सिद्धानां परमागतिः सिद्धिस्सिद्धस्तथा साध्यः साधनो ह्युत्तमस्तथा सुलक्षणः सुमेधावी विद्यावान् विगतान्तरः विज्वरश्च महाबाहुर्बहुलानन्दवर्धनः अव्यक्तपुरुषः प्राज्ञः परज्ञः परमार्थदृक् परापरविनिर्मुक्तो युक्तस्तत्त्वप्रकाशवान् दयावान् भगवान् भावी भावात्मा भावकारणः भवसन्तापनाशश्च पुष्पवान् पण्डितो बुधः प्रत्यक्षवस्तुर्विश्वात्मा प्रत्यग्ब्रह्म सनातनः प्रमाणविगतश्चैव प्रत्याहारनियोजकः प्रणवः प्रणवातीतः प्रमुखः प्रलयात्मकः मृत्युञ्जयो विविक्तात्मा शंकरात्मा परो बपुः परमस्तनुविज्ञेयः परमात्मनि संस्थितः प्रबोधकलनाधारः प्रभाव प्रवरोत्तमः चिदंबरश्चिद्विलासश्चिदाकाशश्चिदुत्तमः चित्तचैतन्यचित्तात्मा देवानां परमागतिः अचेत्यश्चेतनाधारश्चेतनाचित्तविक्रमः चित्तात्मा चेतनारूपो लसत्पङ्कजलोचनः परब्रह्म परं ज्योतिः परं धाम परन्तपः परं सूत्रं परं तन्त्रं पवित्रं परमोहवान् क्षेत्रज्ञः क्षेत्रगः क्षेत्रः क्षेत्राधारः पुरञ्जनः क्षेत्रशून्यो लोकसाक्षी क्षेत्रवान् बहुनायकः योगेन्दो योगपूज्यश्च योग आत्मविदां शुचिः योगमायाधरः स्थाणुरचलः कमलापतिः योगेशो योगनिर्माता योगज्ञानप्रकाशनः योगपालो लोकपालः संसारतमनाशनः गुह्यो गुह्यतमो गुप्तो मुक्तो युक्तः सनातनः गहनो गगनाकारो गंभीरो गणनायकः गोविंदो गोपतिर्गोप्ता गोभागो भावसंस्थितः गोसाक्षी गोतमारिश्च गान्धारो गगनाकृतिः योगयुक्तो भोगयुक्तः शङ्कामुक्त समाधिमान् सहजः सकलेशानः कार्तवीर्यवरप्रदः सरजा विरजाः पुंसो पावनः पापनाशनः
परावरविनिर्मुक्तः परं ज्योतिः पुरातनः नानाज्योतिरनेकात्मा स्वयं ज्योतिः सदाशिवः दिव्यज्योतिर्मयश्चैव सत्यविज्ञानभास्करः नित्यशुद्धः परः पूर्णः प्रकाशः प्रकटोद्भवः प्रमादविगतश्चैव परेशः परविक्रमः योगी योगो योगपश्च योगाभ्यासप्रकाशनः योक्ता मोक्ता विधाता च त्राता पाता निरायुधः नित्यमुक्तो नित्ययुक्तः सत्यः सत्यपराक्रमः सत्त्वशुद्धिकरः सत्त्वस्तथा सत्त्वभृतां गतिः श्रीधरः श्रीबपुः श्रीमान् श्रीनिवासो मरार्चितः श्रीनिधिः श्रीपतिः श्रेष्ठः श्रेयस्कश्चरमाश्रयः त्यागी त्यागार्थसम्पन्नस्त्यागात्मा त्यागविग्रहः त्यागलक्षणसिद्धात्मा त्यागज्ञस्त्यागकारणः भोगो भोक्ता तथा भोग्यो भोगसाधनकारणः भोगी भोगार्थसम्पन्नो भोगज्ञानप्रकाशनः केवलः केशवः कृष्णः कंबासाः कमलालयः कमलासनपूज्यश्च हरिरज्ञानखण्डनः महात्मा महदादिश्च महेशोत्तमवन्दितः मनोबुद्धिविहीनात्मा मानात्मा मानवाधिपः भुवनेशो विभूतिश्च धृतिर्मेधा स्मृतिर्दया दुःखदावानलो बुद्धः प्रबुद्धः परमेश्वरः कामः क्रोधः चैव दम्भदर्पमदापहः अज्ञानतिमिरारिश्च भवारिर्भुवनेश्वरः रूपकृद्रूपभृद्रूपी रूपात्मा रूपकारणः रूपज्ञो रूपसाक्षी च नामरूपो गुणान्तकः अप्रमेयः प्रमेयश्च प्रमाणं प्रणवाश्रयः प्रमाणरहितो चिन्त्यश्चेतनाभिगतोज्वरः अक्षरोऽक्षरमुक्तश्च विज्वरो ज्वरनाशनः विशिष्टो वित्तशास्त्रे च दृष्टो दृष्टान्तवर्जितः गुणेशो गुणकायश्च गुणात्मा गणभावनः अनन्तगुणसम्पन्नो गुणगर्भो गुणाधिपः गणेशो गुणनाथश्च गुणात्मा गणभावनः गणबन्धुर्विवेकात्मा गुणयुक्तः पराक्रमी अतर्क्यः क्रतुरग्निश्च कृतज्ञः सफलाश्रयः यज्ञश्च यज्ञफलदो यज्ञइज्यो मरोत्तमः हिरण्यगर्भः श्रीगर्भः खगर्भः
कुणपेश्वरः मायागर्भो लोकगर्भः स्वयंभूर्भुवनान्तकः निष्पापो निबिडो नन्दी बोधसमाश्रयः बोधात्मा बोधनात्मा च भेदवैतण्डखण्डनः स्वाभाव्यो भावनिर्मुक्तो व्यक्तोऽव्यक्तसमाश्रयः नित्यतृप्तो निराभासो निर्बाणः शरणः सुहृत् गुह्येशो गुणगम्भीरो गुणदोषनिवारणः गुणसङ्गविहीनश्च योगारेर्दर्पनाशनः आनन्दः परमानन्दः स्वानन्दसुखवर्धनः सत्यानन्दश्चिदानन्दः सर्वानन्दपरायणः सद्रूपः सहजः सत्यः स्वानन्दः सुमनोहरः सर्वः सर्वान्तरश्चैव पूर्वात् पूर्वतरस्तथा खमयः खपरः खादिः खं ब्रह्म खतनुः खगः खवासाः खविहीनश्च खनिधिः खपराश्रयः अनन्तश्चादिरूपश्च सूर्यमण्डलमध्यगः अमोघः परमामोघः परोक्षः वरदः कविः विश्वचक्षुर्विश्वसाक्षी विश्वबाहुर्धनेश्वरः धनञ्जयो महातेजास्तेजिष्ठस्तैजसः सुखी ज्योतिर्ज्योतिर्मयो जेता ज्योतिषां ज्योतिरात्मकः ज्योतिषामपि ज्योतिश्च जनको जनमोहनः जितेन्द्रियो जितक्रोधो जितात्मा जितमानसः जितसंगो जितप्राणो जितसंसारवासनः निर्वासनो निरालम्बो निर्योगक्षेमवर्जितः निरीहो निरहङ्कारो निराशीर्निरुपाधिकः नित्यबोधो विविक्तात्मा विशुद्धोत्तमगौरवः विद्यार्थी परमार्थी च श्रद्धार्थी साधनात्मकः प्रत्याहारी निराहारी सर्वाहारपरायणः नित्यशुद्धो निराकाङ्क्षी पारायणपरायणः अणोरणुतरः सूक्ष्मः स्थूलः स्थूलतरस्तथा एकस्तथानेकरूपो विश्वरूपः सनातनः नैकरूपो विरूपात्मा नैकबोधमयोऽपि च नैकनाममयश्चैव नैकविद्याविवर्धनः एकश्चैकान्तिकश्चैव नानाभावविवर्जितः एकाक्षरस्तथा बीजः पूर्णबिम्बः सनातनः मन्त्रवीर्यो मन्त्रबीजः शास्त्रवीर्यो जगत्पतिः नानावीर्यधरश्चैव शक्रेशः पृथिवीपतिः
प्राणेशः प्राणदः प्राणः प्राणायामपरायणः प्राणपञ्चकनिर्मुक्तः कोशपञ्चकवर्जितः निश्चलो निष्कलो संगो निष्प्रपञ्चो निरामयः निराधारो निराकारो निर्विकारो निरञ्जनः निष्प्रतीतो निराभासो निरासक्तो निराकुलः निष्ठा सर्वगतश्चैव निरारम्भो निराश्रयः निरन्तरः सत्त्वगोप्ता शान्तो दान्तो महामुनिः निःशब्दः सुकृतः स्वस्थः सत्यवादी सुरेश्वरः ज्ञानदो ज्ञानविज्ञानी ज्ञानात्मानन्दपूरितः ज्ञानयज्ञविदां दक्षो ज्ञानाग्निर्ज्वलनो बुधः दयावान् भवरोगारिश्चिकित्साचरमागतिः चन्द्रमण्डलमध्यस्थश्चन्द्रकोटि सुशीतलः यन्त्रकृत् परमो यन्त्री यन्त्रारूढोपराजितः यन्त्रविद्यन्त्रवासश्च यन्त्राधारो धराधरः तत्त्वज्ञस्तत्त्वभूतात्मा महत्तत्त्वप्रकाशनः तत्त्वसङ्ख्यानयोगज्ञः सांख्यशास्त्रप्रवर्तकः अनन्तविक्रमो देवो माधवश्च धनेश्वरः साधुः साधुवरिष्ठात्मा सावधानो मरोत्तमः निस्सङ्कल्पो निराधारो दुर्धरो ह्यात्मवित्पतिः आरोग्यसुखदश्चैव प्रवरो वासवस्तथा परेशः परमोदारः प्रत्यक्चैतन्यदुर्गमः दुराधर्षो दुराभासो दूरत्वपरिनाशनः वेदविद्वेदकृद्वेदो वेदात्मा विमलाशयः विविक्तसेवी च तथा संसारश्रमनाशनः ब्रह्मयोनिर्बृहद्योनिर्विश्वयोनिर्विदेहवान् विशालाक्षो विश्वनाथो हाटकाङ्गदभूषणः अबाध्यो जगदाराध्यो जगदार्जवपालनः जनवान् धनवान् धर्मी धर्मगो धर्मवर्धनः अमृतः शाश्वतः साध्यः सिद्धिदः सुमनोहरः खलु ब्रह्म खलु स्थानो मुनीनां परमागतिः उपदृष्टा तथा श्रेष्ठः शुचिर्भूतो ह्यनामयः वेदसिद्धान्तवेद्यश्च मानसाह्लादवर्धनः देहादन्यो गुणादन्यो लोकादन्यो विवेकवित् दुष्टस्वप्नहरश्चैव गुरुवरोत्तमः कर्मी कर्मविनिर्मुक्तः सन्न्यासी साधकेश्वरः सर्वभावविहीनश्च तृष्णासङ्गनिवारकः त्यागी त्यागवपुस्त्यागस्त्यागदानविवर्जितः
त्यागकारणत्यागात्मा सद्गुरुः सुखदायकः दक्षो दक्षादिवन्द्यश्च ज्ञानवादप्रवर्तकः शब्दब्रह्ममयात्मा च शब्दब्रह्मप्रकाशवान् ग्रसिष्णुः प्रभविष्णुश्च सहिष्णुर्विगतान्तरः विद्वत्तमो महावन्द्यो विशालोत्तमवाङ्मुनिः ब्रह्मविद् ब्रह्मभावश्च ब्रह्मर्षिर्ब्राह्मणप्रियः ब्रह्म ब्रह्मप्रकाशात्मा ब्रह्मविद्याप्रकाशनः अत्रिवंशप्रभूतात्मा तापसोत्तमवन्दितः आत्मवासी विधेयात्मा यत्रिवंशविवर्धनः प्रवर्तनो निवृत्तात्मा प्रलयोदकसन्निभः नारायणो महागर्भो भार्गवप्रियकृत्तमः संकल्पदुःखदलनः संसारतमनाशनः त्रिविक्रमस्त्रिधाकारस्त्रिमूर्तिस्त्रिगुणात्मकः भेदत्रयहरश्चैव तापत्रयनिवारकः दोषत्रयविभेदी च संशयार्णवखण्डनः असंशयत्वसम्मूढो ह्यवादीराजनन्दितः राजयोगी महायोगी स्वभावगलितस्तथा पुण्यश्लोकः पवित्राङ्घ्रिर्ध्यानयोगपरायणः ध्यानस्थो ध्यानगम्यश्च विधेयात्मा पुरातनः अविज्ञेयो ह्यन्तरात्मा मुख्यबिम्बसनातनः जीवसञ्जीवनो जीवश्चिद्विलासश्चिदाश्रयः महेन्द्रो मरमान्यश्च योगेन्द्रो योगवित्तमः योगधर्मस्तथा योगस्तत्त्वस्तत्त्वविनिश्चयः नैकबाहुरनन्तात्मा नैकनामपराक्रमः नैकाक्षी नैकपादश्च नाथनाथोत्तमोत्तमः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्ररूपदृक्चैव सहस्रारमयोद्धवः त्रिपादपुरुषश्चैव त्रिपादूर्ध्वस्तथैव च त्र्यम्बकश्च महावीर्यो योगवीर्यविशारदः विजयी विनयी जेता वीतरागी विराजितः रुद्रो रौद्रो महाभीमः प्राज्ञमुख्यः सदा शुचिः अन्तर्ज्योतिरनन्तात्मा प्रत्यगात्मा निरन्तरः अरूपश्चात्मरूपश्च सर्वभाव विनिर्वृतः अन्तःशून्यो बहिःशून्यः शून्यात्मा शून्यभावनः अन्तःपूर्णो बहिःपूर्णः पूर्णात्मा पूर्णभावनः अन्तस्त्यागी बहिस्त्यागी त्यागात्मा सर्वयोगवान् अन्तर्यागी बहिर्यागी सर्वयोगपरायणः अन्तर्भोगी बहिर्भोगी सर्वभोगविदुत्तमः अन्तर्निष्ठो बहिर्निष्ठः
सर्वनिष्ठामयस्तथा बाह्यान्तरविमुक्तश्च बाह्यान्तरविवर्जितः शान्तः शुद्धो विशुद्धश्च निर्वाणः प्रकृतेः परः अकालः कालनेमी च कालकालो जनेश्वरः कालात्मा कालकर्ता च कालज्ञः कालनाशनः कैवल्यपददाता च कैवल्यसुखदायकः कैवल्यकलनाधारो निर्भरो हर्षवर्धनः हृदयस्थो ऋषिकेशो गोविन्दो गर्भवर्जितः सकलागमपूज्यश्च निगमो निगमाश्रयः पराशक्तिः पराकीर्तिः परावृत्तिर्निधिस्मृतिः पराविद्या पराक्षान्तिर्विभक्तिर्युक्तसद्गतिः स्वप्रकाशः प्रकाशात्मा परसंवेदनात्मकः स्वसेव्यः स्वविदां स्वात्मा स्वसंवेद्यो नघः क्षमी स्वानुसन्धानशीलात्मा स्वानुसन्धानगोचरः स्वानुसन्धानशून्यात्मा स्वानुसन्धान आश्रयः स्वबोधदर्पणो भङ्गः कन्दर्पकुलनाशनः ब्रह्मचारी ब्रह्मवेत्ता ब्राह्मणो ब्रह्मवित्तमः तत्त्वबोधः सुधावर्षः पावनः पापपावकः ब्रह्मसूत्रविधेयात्मा ब्रह्मसूत्रार्थनिर्णयः आत्यन्तिको महाकल्पः संकल्पावर्तनाशनः आधिव्याधिहरश्चैव संशयार्णवशोषकः तत्त्वात्मज्ञानसन्देशो महानुभवभावितः आत्मानुभवसम्पन्नः स्वानुभावसुखाश्रयः अचिन्त्यश्च बृहद्भानुः प्रमदोत्कर्षनाशनः अनिकेतप्रशान्तात्मा शून्यवासो जगद्वपुः चिद्गतिश्चिन्मयश्चक्रे मायाचक्रप्रवर्तकः सर्ववर्णविदारम्भे सर्वारम्भपरायणः पुराणः प्रवरो दाता सुन्दरः कनकाङ्गदे अनुसूयात्मजो दत्तः सर्वज्ञः सर्वकामदः कामजित्कामपालश्च कामी कामप्रदागमः कामवान् कामपोषश्च सर्वकामनिवर्तकः सर्वकर्मफलोत्पत्तिः सर्वकामफलप्रदः सर्वकर्मफलैः पूज्यः सर्वकर्मफलाश्रयः विश्वकर्मा कृतात्मा च कृतज्ञः सर्वसाक्षिकः सर्वारम्भपरित्यागी जडोन्मत्तपिशाचवान् भिक्षुर्भिक्षाकरश्चैव भैक्षाहारी निराश्रमी अकूलश्चानुकूलश्च विकलो ह्यकलस्तथा जटिलो वनचारी च
दण्डी मुण्डी च गण्डवान् देहधर्मविहीनात्मा ह्येकाकी सङ्गवर्जितः आश्रम्यनाश्रमारम्भो नाचारी कर्मवर्जितः असन्देही च सन्देही न किञ्चिन्न च किञ्चनः निर्देही देहशून्यश्च नाभावी भावनिर्गतः नाब्रह्म च परब्रह्म स्वयमेव निराकुलः अनघश्चागुरुश्चैव नाथनाथोत्तमो गुरुः द्विभुजः प्राकृतश्चैव जनकश्च पितामहः अनात्मा न च नानात्मा नीतिर्नीतिमताम्बरः सहजः सदृशः सिद्धश्चैकश्चिन्मात्र एव च न कर्तापि च कर्ता च भोक्ता भोगविवर्जितः तुरीयस्तुरीयातीतः स्वच्छः सर्वमयस्तथा सर्वाधिष्ठानरूपश्च सर्वध्येयविवर्जितः सर्वलोकनिवासात्मा सकलोत्तमवन्दितः देहभृद्देहकृच्चैव देहात्मा देहभावनः देही देहविभक्तश्च देहभावप्रकाशनः लयस्थो लयविच्चैव लयाभावश्च बोधवान् लयातीतो लयस्यान्तो लयभावनिवारणः विमुखः प्रमुखश्चैव प्रत्यङ्मुखवदाचरी विश्वभुग् विश्वधिग्विश्वो विश्वक्षेमकरस्तथा अविक्षिप्तो प्रमादी च परर्धिः परमार्थदृक् स्वानुभावविहीनश्च स्वानुभावप्रकाशनः निरिन्द्रियश्च निर्बुद्धिर्निराभासो निराकृतः निरहङ्कार रूपात्मा निर्बपुः सकलाश्रयः शोकदुःखहरश्चैव भोगमोक्षफलप्रदः सुप्रसन्नस्तथा सूक्ष्मः शब्दब्रह्मार्थसङ्ग्रहः आगमापायशून्यश्च स्थानदश्च सताङ्गतिः अकृतः सुकृतश्चैव कृतकर्मा विनिर्वृतः भेदत्रयवरश्चैव देहत्रय विनिर्गतः सर्वकाममयश्चैव सर्वकामनिवर्तकः सिद्धेश्वरो जरः पञ्चबाणदर्पहुताशनः चतुरक्षरबीजात्मा स्वभूश्चित्कीर्तिभूषणः अगाधबुद्धिरक्षुब्धश्चन्द्रसूर्याग्निलोचनः यमदंष्ट्रोतिसंहर्ता परमानन्दसागरः लीला विश्वम्भरो भानुर्भैरवो भीमलोचनः ब्रह्मचर्याम्बरः कालस्त्वचलश्चलनान्तकः आदिदेवो जगद्यो निर्वासवारिविमर्दनः विकर्म कर्म कर्मज्ञो अनन्यगमको गमः अबद्धकर्मशून्यश्च कामरागकुलक्षयः योगान्धकारमथनः
पद्मजन्मादिवन्दितः भक्तकामोऽग्रजश्चक्रे भावनिर्भावभावकः भेदान्तको महानग्र्यो निगूहो गोचरान्तकः कालाग्निशमनः शङ्खचक्रपद्मगदाधरः दीप्तो दीनपतिः शास्ता स्वच्छन्दो मुक्तिदायकः व्योमधर्माम्बरो भेत्ता भस्मधारी धराधरः धर्मगुप्तोऽन्वयात्मा च व्यतिरेकार्थनिर्णयः एकानेकगुणाभासाभासनिर्भासवर्जितः भावाभावस्वभावात्मा भावाभावविभाववित् योगी हृदयविश्रान्तोऽनन्तविद्याविवर्धनः विघ्नान्तकस्त्रिकालज्ञस्तत्त्वात्मा ज्ञानसागरः इतीदं दत्तसाहस्रं सायं प्रातः पठेत्तु यः स इहामुत्र लभते निर्वाणं परमं सुखम् गुरुवारे दत्तभक्तो भक्तिभावसमन्वितः पठेत् सदैव तो ह्येतत् सौलभेत् चिन्तितं ध्रुवम् इति श्रीमद्दत्तात्रेयपुराणोक्तम् श्रीमद्दत्तात्रेयसहस्रनामस्तोत्रं सम्पूर्णम् नामरूपात्मकं चैव अवाङ्मनसगोचरं सर्वं दत्तात्मकं विश्वं भावाभावोद्भवात्मकम् इति श्रीपरमं दिव्यं पवित्रं पापनाशनं दत्तात्रेयसहस्राख्यं नामस्तोत्रं कृतं मया अतीतानागतं चैव वर्तमानं तथैव च तद्विदुर्ये पठत्येतत् गुह्याद्गुह्यतरं परम् श्रुत्वेदं परमं पुण्यं मर्त्यो इहमृतमश्नुते सहस्रनामकं स्तोत्रं श्रद्धया परया भुवि इदं स्तोत्रमुपाश्रित्य मर्त्यश्चात्मनि संस्थितः परं स्थानमवाप्नोति शङ्करं प्रकृतेः परम् एकैकमक्षरं पुंसाम् अणिमाद्यष्टसिद्धिदं सर्वपापहरं चैव ब्रह्मनिर्वाणदायकम् शिवं पूर्णं परं चैव नित्यं शुद्धं निरञ्जनं निधानं परमं दिव्यं दत्तात्रेयं जगद्गुरुं निरीहं प्रतिमाशून्यं सत्वगं गगनोपमं विशुद्धमक्षरं पूर्णं दत्तात्रेयं जगद्गुरुम् अवाच्यं प्रणवातीतं निष्प्रपञ्चं निराकुलं सत्यं सिद्धं मनोगम्यं दत्तात्रेयं जगद्गुरुम् कारणं कारणानां च नामरूपविवर्जितं परमं परमानन्दं दत्तात्रेयं जगद्गुरुम् शाश्वतं सहजं शान्तं पवित्रं च गुणातिगं सत्यं सनातनं सूक्ष्मं दत्तात्रेयं जगद्गुरुम्
निराकारं निराभासं निष्कलङ्कं निरामयं निरालम्बं निजानन्दं दत्तात्रेयं जगद्गुरुम् देशकालार्थनिर्मुक्तं देशकालसमाश्रयं परापरविनिर्मुक्तं दत्तात्रेयं जगद्गुरुम् निरीश्वरं निर्विकारं निर्मलज्ञानरूपिणं गुणादन्यमहं वन्दे दत्तात्रेयं जगद्गुरुम् यो इदं पठते नित्यं पाठयेद्वा समाहितः सर्वान् कामान् वाप्नोति दत्तात्रेयप्रसादतः इतीदं दत्तसाहस्रं सायं प्रातः पठेत्तु यः स इहामुत्र लभते निर्वाणं परमं सुखम् गुरुवारे दत्तभक्तो भक्तिभावसमन्वितः पठेत् सदैव तो ह्येतत् सो लभेच्चिन्तितं ध्रुवम् इति श्रीब्रह्माण्डपुराणे अनुकूलागमे सनत्कुमार ब्रह्मऋषिसंवादे श्रीदत्तात्रेयसहस्रनामस्तोत्रं सम्पूर्णम्। श्रीदत्तात्रेयार्पणमस्तु।